श्री कृष्णाय नमः। श्री गोपीजनवल्लभाय नमः। श्री शुक उवाच अथ सर्वगुणोपेतः कालः परमशोभनः यर्हेवाजनजन्मर्क्षं सान्तर्क्ष्यग्रहतारकम् दिशः प्रसेदुर्गगनं निर्मलोडुगणोदयं महीमङ्गलभूयिष्ठ पुरक्रामप्रजाकरा नद्यः प्रसन्नसलिला हृदा जलरुहश्रियः द्विजालिकुलसन्नाद स्तवका वनराजयः ववौ वायुः सुखस्पर्शः पुण्यगन्धवः शुचिः अग्नयश्च द्विजातीनां शान्तास्तत्र समिन्धत मनांस्यासन् प्रसन्नानि साधूनाम् असुरद्रुहां जायमाने जने तस्मिन् नेदुर्दुन्दुभयो दिवि जगुः किन्नरगन्धर्वाः तुष्टुवुः सिद्धचारणाः विद्याधर्यश्च नृतुः अप्सरोभिः समं तदा मुमुचुर्मुनयो देवाः सुमनांसि मुदान्विताः मन्दं मन्दं जलधरा जगर्जुरनुसागरम् निशीथे तम उद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीत् यथा प्राच्यां दिशीन्दूरिव पुष्कलः। श्रीबालकृष्णाय नमः।